विघ्नराज महादिव्यतेज महादेवपुत्र महामहिमचित्रा भवद्भव्यविघ्नेश्वरं विघ्नराज सदा पाहि मां देव श्रीविघ्ननाथ तनौ नागभूषं गणे पञ्चपुष्पं महादिव्यकायं दिक्पालाधिपालम् काणिपाककूपोद्भवं मोक्षदातं सदा रक्ष मां देव श्रीविघ्ननाथ सदा श्रीकरं शुभकरं नाममन्त्रं सदा स्मरणमात्रेण विघ्नापहारम् पुनीतं पवित्रं महेशं सुपुत्रं सदा पाहि मां देव श्रीविघ्नराज कूपस्थो निवासं काणिपाकक्षेत्रं महापापनाशं सदा सुप्रकाशम् गणेशं विघ्नेशं महेशं सुरेशं सदा पाहि मां देव श्रीविघ्नराज गौरी आत्मजा मातृसेवानुपुत्रं कूपो संस्थितं नित्यक्षीराभिषेकम् पञ्चभूतादिविनुतप्रभावं सदा रक्ष मां देव श्रीविघ्नराज त्रिशूलं त्रिनेत्रं कराभ्यां मोदकं पदाम्भोजनं राय कामं दधानम् महावक्रतुण्डं सुराणां प्रधानं सदा पाहि मां देव श्रीविघ्नराज महादेवपुत्रं गणाधिपत्यम् अमेयम् अमोघं महामहिमचित्रम् अपर्णासुपुत्रं सदा सच्चरित्रं सदा रक्ष मां देव